अमेरिका यात्रायां गता केन्द्रीय वित्तमन्त्री निर्मला सीतारमणवर्या वाशिंग्टन नगरे G20 राष्ट्राणां वित्तमन्त्रिणाम् अथ सेंट्रल बैंकस्य अधिशासकस्य उपवेशने सहभागं कृतवती। इदम् उपवेशनं कोरोना महामार्याः पश्चात् समुन्नयने, जलवायु परिवर्तने, अन्ताराष्ट्रिय कराधाने च केन्द्रितमासीत्। एकम् उद्योगजगतः सम्मेलनमपि सम्बोधितम्। विदेशमन्त्री डॉक्टर एस जयशंकरः येरेवाने आर्मेनियायाः स्वीय समकक्षं मिलितवान्। सम्पर्कसेवा सुविधायाः समेधने चर्चा। चाबहारम् इंटरनेशनल नॉर्थ साउथ ट्रांसपोर्ट कॉरिडोर इति परियोजनायां समावेशाय प्रदत्तः प्रस्तावः। राष्ट्रपतिः अद्य प्रभृति लद्दाख जम्मू कश्मीरयोः दिनद्वयस्य यात्रायै प्रस्थास्यति। लेहे सिन्धु दर्शनं पूजार्चना च विधास्यति। उधमपुरे सशस्त्रबलैः समं संवादं करिष्यति। करगिल युद्धस्मारके श्रद्धाञ्जलिम् अर्पयिष्यति। राष्ट्रपतिः सैनिकैः समं विजयदशमी पर्व आमानयिष्यति। प्रशासनेन पाम ऑयल, दाडिमपत्रक तैलस्य अथ सुपत्र तैलस्य अपक्व प्रकारेषु आगामी वर्षस्य मार्च मासं यावत् कृषि उपकरे अपचितिः कृतास्ति। अयम् उत्सवकाले खाद्यतैलानां मूल्यं न्यूनीकर्तुं सरलतया उपलब्धतां च समेधितुं साहाय्यं प्राप्स्यते। सैफ फुटबॉल चैंपियनशिप इति स्पर्धायां भारतीय कन्दुकक्रीडादलं निर्णायकचक्रे प्रविष्टम्। अत्र स्पर्धायां भारतेन मालदीवदलं 3-1 अङ्कस्य अन्तरालेन पराभूतम्। शनिवासरे भविष्यति भारत-नेपालयोः मध्ये निर्णायकचक्रीया प्रतिस्पर्धा। अथ क्रीडावार्तासु एकस्यां रोमाञ्चक स्पर्धायां कोलकाता नाइट राइडर्स दलेन दिल्ली कैपिटल्स वृन्दं पराभूतम्। निर्णायकचक्रे च प्रविष्टम्। केकेआर दलस्य चेन्नई सुपर किंग्स वृन्देन समं श्वः भविष्यति स्पर्धा। अभिवादये, अहमस्मि हेमलता। अत्र भवतां भवतीनां च स्वागतं। डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन् अथ वार्ताः विस्तृतीकृताः। अमेरिका यात्रायां गता केन्द्रीय वित्तमन्त्री निर्मला सीतारमण वर्या वाशिंग्टन नगरे G20 राष्ट्राणां वित्तमन्त्रिणाम् अथ च सेंट्रल बैंकस्य अधिशासकस्य उपवेशने उपातिष्ठत्। इदम् उपवेशनं कोरोना महामार्याः 50 समुन्नयने, जलवायु परिवर्तने, अन्ताराष्ट्रिय कराधाने च केन्द्रितम् आसीत्। वित्तमन्त्री निर्मला सीतारमणः उद्योगजगतः प्रमुखप्रतिनिधिभिः साकम् अपि उपवेशनानि कृतवती। वित्तमन्त्रिणा एकम् उद्योगजगतः सम्मेलनम् अपि सम्बोधितम्। विदेशमन्त्री डॉक्टर एस जयशंकरः मध्य एशियायाः देशत्रयस्य यात्रायाम् अस्ति। निजयात्रायाः अन्तिमे चरणे सः गतदिने आर्मेनियायाः देशं सम्प्राप्तः। विदेशमन्त्री तत्र आर्मेनियायाः विदेशमन्त्रिणम् अरारात् मिर्ज़ोयानं मिलितवान्। देशयोः मध्ये द्विपक्षीय सहयोगं संवर्धयितुं विचारविमर्शः विहितः। उभौ अपि नेतारौ व्यापार, शिक्षा, सांस्कृतिक आदानप्रदानस्य विस्ताराय सहमतिं प्रकटितवन्तौ। अत्रान्तरे इंटरनेशनल नॉर्थ साउथ ट्रांसपोर्ट कॉरिडोर इति सम्पर्कसेवा समेतेषु अनेकेषु विषयेषु सुदृढ सहयोगस्य समेधनाय चर्चा विहिता। एस जयशंकरः महात्मा गान्धिनः प्रतिमायां श्रद्धासुमनांसि अर्पितवान्। राष्ट्रपतिः रामनाथ कोविन्दः अद्य प्रभृति लद्दाख जम्मू कश्मीरयोः दिनद्वयस्य यात्रायै प्रस्थास्यति। राष्ट्रपतिः लेहे सिन्धु दर्शनं पूजार्चनां च विधास्यति। अनन्तरम् उधमपुर सशस्त्रबलैः समं संवादं करिष्यति। राष्ट्रपतिः कोविन्दः शुक्रवासरे द्रास क्षेत्रे प्रतिष्ठापिते करगिल युद्धस्मारके श्रद्धाञ्जलिम् अर्पयिष्यति। सेनायाः अधिकारिभिः सैनिकैः सह वार्तालापम् अपि करिष्यति। राष्ट्रपतिः सैनिकैः समं विजयदशमी पर्व आमानयिष्यति।
भारतस्य उपराष्ट्रपतिः एम वेंकैया नायडुः अरुणाचलप्रदेशस्य यात्रां कृतवान्। तदीयाम् एतां यात्रायाम् अभिलक्ष्य चीनस्य आपत्तिं निराकृतवान्। तेन उक्तं यत् अरुणाचलप्रदेशः भारतस्य अभिन्नम् अङ्गम् अस्ति। विदेशमन्त्रालयस्य प्रवक्ता अरिन्दम बागची कथितवान् यत् भारतीयनेतारः भारतस्य कस्यापि राज्यस्य यात्रां कर्तुं शक्नुवन्ति। अत्र चीनस्य आपत्तेः नास्ति किमपि कारणम्। प्रवक्ता बागची उक्तवान् यत् वयं चीनस्य आधिकारिक प्रवक्तुः टिप्पणीः दृष्टवन्तः। एतादृशं वक्तव्यं सर्वथा वयं निराकुर्मः। एतदतिरिच्य विदेशमन्त्रालयस्य प्रवक्ता कथितवान् यत् यथा अस्माभिः पूर्वमपि कथितं यत् भारत-चीन सीमायां पश्चिमी क्षेत्रे नियन्त्रणरेखायां वर्तमाना स्थितिः चीनद्वारा द्विपक्षीय सन्धेः उल्लङ्घनं कारणेन उत्पन्ना अस्ति। सममेव तेन चीनी पक्षतः आशा प्रकटिता यत् चीनदेशः द्विपक्षीय सन्धीनां नियमानां च सर्वसम्भवं पालनं करिष्यति। अथ नियन्त्रणरेखायां प्रवर्तमानानां स्थितीनां यथाशीघ्रं समाधानाय कार्यम् आचरिष्यति। प्रधानमन्त्री नरेन्द्र मोदी ह्यः देशस्य प्रगतिम् इतोपि वर्धयितुं प्रधानमन्त्री गतिशक्ति मास्टर् प्लान् इति एतस्याः परियोजनायाः शुभारम्भं कृतवान्। 21तमस्य न्यू इण्डिया इत्येतस्य निर्माणं गतिप्रदानाय प्रारब्धेन एतेन योजना माध्यमेन अर्थव्यवस्थायां वृद्धिः भविष्यति। वृत्तेः अर्जनस्य अवसराः अपि उत्पन्नाः भविष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी पीएम गतिशक्ति नेशनल मास्टर प्लान इति परियोजनाम् आत्मनिर्भरतायाः संकल्पत्वेन प्रतिपादितवान्। गतिशक्ति के इस महाअभियान के केंद्र में हैं भारत के लोग, भारत की इंडस्ट्री, भारत का व्यापार जगत, भारत के मैन्युफैक्चरर्स, भारत के किसान, भारत का गांव। ये भारत की वर्तमान और आने वाली पीढ़ियों को 21वीं सदी के भारत के निर्माण के लिए नई ऊर्जा देगा। उनके रास्ते के अवरोध समाप्त करेगा। प्रधानमंत्री उक्तवान् यत् वयं न केवलं परियोजनाः निर्धारितसमये एव पूरयिष्यामः, परं कार्यविधां विकसितवन्तः। समयात् प्रागेव परियोजनानां पूरणाय प्रयासाः विधीयन्ते। आज का मंत्र है विल फॉर प्रोग्रेस, वर्क फॉर प्रोग्रेस, वेल्थ फॉर प्रोग्रेस, प्लान फॉर प्रोग्रेस, प्रेफरेंस फॉर प्रोग्रेस। हमने न सिर्फ परियोजनाओं को तय समय सीमा में पूरा करने का वर्क कल्चर विकसित किया, बल्कि आज समय से पहले प्रोजेक्ट पूरे करने का प्रयास हो रहा है। अगर आज भारत आधुनिक इंफ्रास्ट्रक्चर के निर्माण के लिए ज्यादा से ज्यादा इन्वेस्टमेंट करने के लिए प्रतिबद्ध है, तो वही आज का भारत हर वो कदम भी उठा रहा है जिससे प्रोजेक्ट्स में देरी ना हो। प्रशासनेन गतदिने देशे कृष्णांगारस्य अल्पतायाः सूचना निराकृता। उक्तं यत् सर्वेभ्यः स्रोतोभ्यः थर्मल पावर प्वाइंट इति संयंत्रे कृष्णांगारस्य आपूर्तौ वृद्धिः आपन्ना अस्ति। कृष्णांगारोत्खनन मंत्री प्रह्लाद जोशी उक्तवान् यत् कोल इंडिया लिमिटेड सहिता कृष्णांगारस्य सञ्चयी आपूर्तिः मंगलवासरे 2 मिलियन टनमितात् अपि अधिका अंकिता। कृष्णांगारोत्खनन मंत्री दक्षिण पूर्वीय कोलफील्ड्स इति परिसरस्य दीपका कृष्णांगारोत्खननस्य साइलो लोडिंग सिस्टम इति प्रणाल्याः यात्रां कृतवान्। अनन्तरं छत्तीसगढ़े वार्ताहरैः समं संवादं साधितवान्। केन्द्रीयमन्त्रिणा कथितं यत् विद्युत् संयंत्रैः सह पर्याप्तमात्रायाम् आपूर्तिं सुनिश्चेतुं विद्युत् संयंत्राणि कृष्णांगार प्रेषणे अतोपि वृद्धिः आपादयिष्यते। बिजली उत्पादन के लिए आज के दिन में 1.1 मिलियन टन कोयला जरूरत है
और हम आज के दिन ऑलरेडी 2 मिलियन कर चुके हैं। थोड़ा थोड़ा इसके कारण स्टॉक भी बढ़ रहे हैं और मैं इतना आश्वस्त करता हूँ, देश में बिजली उत्पादन के लिए आपूर्ति पूरा करने के लिए कोई समस्या नहीं होगी। अमेरिकायाः निजयात्रावधौ वित्तमन्त्री निर्मला सीतारमणः कृष्णाङ्गारस्य अल्पतायाः सूचनां सर्वथा निराकृतवती। वित्तमन्त्री अमेरिकायाः बोस्टन् स्थले हार्वर्ड केनेडी विद्यालये समायोजिते कार्यक्रमे सहभागितां कृतवती। कार्यक्रमस्य विषयः यत्र संरचनात्मक परिष्कारः अथ समावेशी विकासः भारतस्य अनुभवः इति आसीत्। इमं कार्यक्रमं सम्बोधयन्ती निर्मला सीतारमणः उक्त वक्तव्यं प्रकाशितवती। The energy minister, the power minister, is on record only 2 days ago when he said absolutely baseless information is floating around that there's probably shortage of coal, shortage of other inventories, which will lead to a sudden gap in the supply demand situation in the energy consumption. Absolute baseless. There's no shortage of anything. In fact, if I recall the minister's statement, every power producing installation has the next 4 days stock absolutely available within their own premises, and the supply chain has not broken at all. देशे कोरोना सूच्यौषध प्रयोगाभियानं द्रुतगत्या प्रवर्तमानमस्ति। साम्प्रतं यावत् 78,96,90 कोटि जनाः सूच्यौषधं प्राप्तवन्तः। स्वास्थ्यमन्त्रालयस्य अनुसारं गते सायं 7 वादनं यावत् भारते 37,032 लक्ष लाभार्थिनः सूच्यौषधं स्वीकृतवन्तः। देशे संक्रमणस्य सर्वाधिक दुष्प्रभावितान् समूहान् कोरोनातः परित्रातुं प्रभावी उपकरणरूपेण सूच्यौषध प्रदानस्य नियमित समीक्षा विधीयमाना अस्ति। आजादी का अमृत महोत्सव इति कार्यक्रमम् अविस्मरणीयं यथा स्यात् तदर्थं प्रैष्य विभागः राष्ट्रिय प्रैष्य सप्ताहम् आयोजयिष्यति। एषः सप्ताहः अक्टोबर् 11 दिनाङ्कतः आरभ्य सप्तदशमीं यावत् प्रचलिष्यति। अस्यामेव श्रृङ्खलायाम् ओडिशायाः 6 नायकेषु 6 विशेषावरणानि अपि प्रकाशितानि। एकस्मिन् समारोहे केन्द्रीय संचारमन्त्री अश्विनी वैष्णवः अथ केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः ओडिशायाः न तावत् प्रसिद्धानां स्वाधीनता सेनानीनां स्मरणे विशिष्टावरणं विमोचितवान्। एतेषां सेनानीनां नामानि सन्ति बक्सी जगबन्धु वीरताङ्गतः बाजी राउतः, वीरंगतः जयी राजगुरुः, वीरंगतः चाखी खुंटिया, वीरंगतः चकरा बिशोई अथ पार्वती गिरिः इति। अत्रावसरे शिक्षामन्त्री धर्मेन्द्र प्रधानः प्रधानमन्त्रिणे धन्यवादं प्रकटितवान्। उक्तं यत् प्रधानमन्त्रिणः परिकल्पना माध्यमेन सम्भव यत् अद्य वयं स्वतन्त्रतायाः प्राप्त्यर्थं वीरंगतान् सैनिकान् स्मरामः। प्रशासनेन पाम ऑयल, दाडिमपत्रक तैलस्य अथ च सुपत्र तैलस्य अपक्व प्रकारेषु आगामी वर्षस्य मार्च मासं यावत् कृषि उपकरे अपचितिः कृता अस्ति। अयं तादृशोपक्रमः अस्ति येन उत्सवकाले खाद्यतैलानां मूल्यं न्यूनीकर्तुं सरलतया उपलब्धतां च समेधितुं साहाय्यं प्राप्स्यते। केन्द्रीय अप्रत्यक्षकर सीमा शुल्क